नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। अविरल शब्द घनौघ प्रक्षालित सकल भूतल कलंका मुनिभिरुपासित तीर्था सरस्वती हरतु नो दुरितान् अज्ञानतिमिरान्धानां ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। श्री परम गुरुवे नमः। परंपराचार्य गुरुवे नमः। सकल कलुष विध्वंसकम श्रेयसां परिवर्धकम धर्म संबंधकम भव्य जीव मन प्रतिबोधकारकम पुण्य प्रकाशकम पाप प्रणाशकमिदं शास्त्रम श्री प्रवचन सार नामधेयम्। अस्य मूल ग्रंथकर्तारः श्री सर्वज्ञ देवाः तदुत्तर ग्रंथकर्तारः श्री गंधर देवाः प्रतिगंधर देवास्तेषां वचनानुसारमासाद्य आचार्य कुंद देव विरचितं श्रोतारः सावधानतया शृण्वन्तु। मंगलं भगवान् वीरो मंगलं गौतमो गणी मंगलं कुंद कुंदार्यो जैन धर्मोस्तु मंगलम सर्वमंगल मांगल्यं सर्वकल्याणकारकं प्रधानं सर्वधर्माणां जैनं जयतु शासनम्। एष सुरासुरमणुसिन्ध वन्दितं धोदघायिकं मलं प्रणमामि वर्धमानं तीर्थं धम्मस्कतारम् सर्वव्याप्येकचिद्रूपस्वरूपाय परात्मने सोपलब्धिप्रसिद्धाय ज्ञानानन्दात्मने नमः। नमः परमचैतन्य ज्ञानानन्दात्मने नमः। आचार्य जयसेन कृत मंगलाचरणम। नमः परम चैतन्य स्वात्मोत्थ सुख संपदे परमागम साराय सिद्धाय परमेष्ठिने। आचार्य कुंद देव विरचितं प्रवचन सार ग्रंथम अस्माकं समक्षं विद्यते। अस्य ग्रन्थस्य 33तमी गाथा स्वीकृत्य वयम् अद्य किञ्चित् पठिष्यामः। सर्वेषाम् अनुरोधः अस्ति यत् ग्रन्थं स्वीकृत्य तिष्ठन्तु। अस्मिन् ग्रन्थे प्रवचनसारग्रन्थे प्रवचनसारग्रन्थः मुख्यतया त्रीणि अधिकाराणि वर्तन्ते। ते च ज्ञानतत्त्वप्रज्ञापनं ज्ञेयतत्त्वप्रज्ञापनं तथा च चरणानुयोगसूचकचूलिका इति। अस्य प्रथमः अधिकारः वर्तते ज्ञानतत्त्वप्रज्ञापन इति। अस्मिन् अधिकारे पुनः 4 अन्तराधिकाराः वर्तन्ते। ते च शुद्धोपयोग अधिकारः ज्ञानाधिकारः सुखाधिकारः तथा च शुभ परिणामाधिकारः। अस्यापि ज्ञानाधिकारः इत्यस्य अधिकारस्य 33तमी गाथा वयम् अद्य पठामः। एकवारं गाथा पाठं वयं कुर्मः। सर्वेषां समक्षम् अस्ति। अस्तु। जो हि सुदेण विजानति अपाणं जानगं सहावेण तं सुद केवलिमिसिणो भणन्ति लोगपदीवयरा। एकवारं पुनः सम्भूय
जो हि सुदेण विजानति अपाणं जानगं सहावेण तं सुद केवलिमिसिणो भणन्ति लोगपदीवयरा। एषा गाथा किमर्थं मया स्वीकृता अद्य स्वाध्यायस्य कृते? तर्हि अस्मिन् गाथायां मूलगाथायां तु किमपि विशेषं नास्ति, परन्तु अस्य उत्थानिकाया वर्तते तस्मिन् एका पङ्क्ति मह्यं बहु रोचते। सा च एकवारं वयं पठामः। अथ केवलज्ञानी श्रुतज्ञानिनोः अविशेषदर्शनेन विशेषाकाङ्क्षा क्षोभं क्षपयति। किमुक्तं? विशेषाकाङ्क्षा क्षोभं क्षपयति। वयं सर्वेपि अधुना तु विद्यार्थीजीवने सन्ति। पठनाय एव वयम् अत्र आगताः सन्ति। तथा च एतत्तु संभाषणं शिबिरं वर्तते, परन्तु प्रतिदिनमेव अस्माकं तु अध्ययनक्रमः वर्तते एव। संस्कृतं नास्ति, परन्तु अन्ये विषयाः ये सन्ति तेषाम् अध्ययनं वयं प्रतिदिनमेव कुर्वन्ति। तथा च घण्टाद्वयम् इति नास्ति, परन्तु 8-9 घण्टापर्यन्तमपि वयं अध्ययनं कुर्वन्ति। अस्माकं लक्ष्यमपि यत् अत्र 5 वर्षीय अध्ययनकाले अस्माकं बहु अध्ययनं भवेत् इति। परन्तु अध्ययनेन सह अस्माकं क्षोभमपि वर्तते। कीदृशः क्षोभः वर्तते? यत् मया तु किमपि न ज्ञातम्, ओहो 3 वर्षाणि तु गतानि, किञ्चिदेव कालम् अवशिष्टं वर्तते, कथम् एतत् पर्यन्तं जिनागमः तु अथाह वर्तते, कथं मया तस्य अध्ययनं भवेदिति। तर्हि क्षोभं तु वर्तते एव। स्वीकृतं न स्वीकृतं? स्वीकृतं, क्षोभं वर्तते एव। अस्तु, तर्हि जिनागमः तु अस्माकं क्षोभस्य नाशाय वर्तते। तर्हि एतत् कथं सम्यक् अस्ति यत् जिनागमस्य अध्ययनेन एव अस्माकं क्षोभः वर्तते इति। एतत् तु सम्यक् नास्ति। अतः आचार्येण एतत् पूर्वमेव ज्ञातं यत् यदा वयं शनैः जिनागमस्य अभ्यासः करिष्यामः तर्हि क्षोभः अपि भविष्यत्येव। अतः तस्य उपायः अत्रैव प्रस्तुतः अस्ति। कः उपायः वर्तते? अथ केवलज्ञानी श्रुतज्ञानिनोः अविशेषदर्शनेन। किमस्ति? अविशेषदर्शनेन। मूलतः ग्रन्थे किं प्रकरणम् अस्ति यत् अस्मिन् अधिकारे केवलज्ञानस्य क्षायिज्ञानस्य स्वरूपं वर्णितमस्ति। तत् स्वरूपं किमर्थं वर्णितम् इति अस्यैव ग्रन्थस्य 14तमी गाथायां लिखितमस्ति। एकवारं पश्यन्तु, क्षम्यतां, 13तमी गाथायाम् अस्ति। तत्र उत्थानिकायाम् अस्ति, तत्र शुद्धोपयोगफलम् आत्मनः प्रोत्साहनार्थम् अभिष्टौति। किमस्ति? आत्मनः प्रोत्साहनार्थम् एकः साधकः जीवः वर्तते, तस्य कृते शुद्धोपयोगः करणीयः इति उपदेशः वर्तते। परन्तु किमर्थं शुद्धोपयोगः करणीयः इति प्रश्नः जायते। तर्हि शुद्धोपयोगफलम् आत्मनः प्रोत्साहनार्थं साधकजीवः यथा शुद्धोपयोगे उत्साह प्रदर्शनं करोति, तथैव आचार्यः शुद्धोपयोगफलं प्रदर्शयन्ति। शुद्धोपयोगफलं किमस्ति? ज्ञानं, क्षायिज्ञानं तथा च क्षायिकसुखम्। एतत् शुद्धोपयोगफलम् आत्मनः प्रोत्साहनार्थम् अभिष्टौति। यदि वयं शुद्धोपयोगम् अङ्गीकुर्मः तदा भविष्यति क्षायिज्ञानं तथा च क्षायिकसुखम् अस्माकं कृते भविष्यतः। परन्तु साधनाक्रमेण यदि वयं पश्यामः तर्हि सद्यः तु क्षायिज्ञानं क्षायिकसुखं न लभ्यते, अतः खेदः जायते, क्षोभः वर्तते यत् एतत् पर्यन्तं कालं गतं, परन्तु फलं न अवाप्तम् अस्माभिः। तर्हि
तत्क्षोभस्य नाशाय उपायः एषः वर्तते। किमस्ति उपायः? केवलज्ञानिनोः नाम सर्वज्ञ भगवतः, श्रुतज्ञानिनोः नाम अस्माकम् अविशेषदर्शनेन किमपि भेदः, कोऽपि भेदः नास्ति इति कथनेन अस्माकं यत् क्षोभः वर्तते तस्य नाशः आचार्येण क्रियते। प्रकरणं तु केवल प्रदर्शनस्य स्वरूपकथनस्य अस्ति, परन्तु क्षोभविनाशाय एव अत्र श्रुतज्ञानिनोः अपि स्वरूपं वर्णितमस्ति। टीका एकवारं पश्यामः। प्रकरणं तु स्पष्टमस्ति यत् केवलज्ञानस्वरूपदर्शनेन साधकजीवस्य क्षोभः वर्तते, यत् मया तु अधुनापि तत्फलं न अवाप्तम्, अतः तत्क्षोभस्य नाशाय केवलज्ञानिनोः श्रुतज्ञानिनश्च अविशेषदर्शनम् अत्र क्रियते। यथा भगवान् युगपत्परिणत समस्त चैतन्य विशेषशालिना केवलज्ञानेन, केवलज्ञानस्य किं स्वरूपमस्ति अत्र? युगपत्परिणत समस्त चैतन्य विशेषशालिना, अर्थात केवलज्ञाने चैतन्यस्य यानि अपि विशेषणानि सन्ति ते युगपदेव परिणतानि सन्ति। अतः युगपत्परिणत समस्त चैतन्य विशेषशाली केवलज्ञानम्। युगपत्परिणत समस्त विशेषशालिना केवलज्ञानेन किं कुर्वन्ति सर्वज्ञ भगवन्तः? केवलज्ञानेन अनादिनिधन निष्कारण असाधारण स्वसंचेत्यमान चैतन्य सामान्य महिमनश्चेतक स्वभावेन एकत्वात्। केवलज्ञानेन किं कुर्वन्ति? अनादिनिधनम्। अधुना आत्मनः किं विशेषणम् अस्ति इति वर्णयन्ति आचार्याः। अनादिनिधनं, निष्कारणम्, असाधारणं, स्वसंचेत्यमानं तथा च चैतन्यसामान्यम् इति। अनादिनिधनं, निष्कारणम्, असाधारणं, स्वसंचेत्यमानं तथा च चैतन्यसामान्यं। चैतन्यसामान्यस्य एतानि विशेषणानि वर्णितानि सन्ति। किमस्ति? अनादिनिधनमस्ति, निष्कारणमस्ति। एतेषु विशेषणेषु कार्यकारणभावमपि कथयितुं शक्यन्ते। कथम्? अनादिनिधनत्वेन एव निष्कारणः। यत्किमपि अनादिनिधनमस्ति तदेव निष्कारणमपि अस्ति। यतोहि साधिकार्यस्य एव कारणं वयं कथयितुं शक्नुमः। अतः अनादिनिधनं सर्वैः अवगम्यते न वा? कोऽपि प्रश्नः यदि वर्तते तर्हि हस्तम् उत्थाय भवन्तः प्रष्टुं शक्नुवन्ति। केवलज्ञानेन अनादिनिधनं यत्किमपि अनादिनिधनम् अस्ति स निष्कारणमपि वर्तते एव। तथा च यत् निष्कारणम् अस्ति तत् निश्चयेन असाधारणमपि अस्ति। अतः अनादिनिधनं, निष्कारणम्, असाधारणं तथा च केन तस्य ज्ञानं भवति तदेव उक्तं। स्वसंचेत्यमान, स्वकीयज्ञानेन एव तस्य बोधः भवति। अतः स्वसंचेत्यमान किमस्ति? चैतन्यसामान्य महिमन्। चैतन्यसामान्यस्य महिमा ईदृशः वर्तते यत् स अनादिनिधनः अस्ति, निष्कारणम् अस्ति, असाधारणम् अस्ति तथा च स्वसंचेत्यमानमपि अस्ति। एतादृशस्य आत्मनः सञ्चेतनत्वात्, चेतक स्वभावेन एकत्वात्। कथमस्ति केवली भगवान्? यत् आत्मनः चेतक स्वभावेन, तेषां स्वरूपं किमस्ति? यत् ते आत्मनः चेतकाः वर्तन्ते, आत्मनः एव ज्ञानं तेषाम् अस्ति। अतः चैतन्यसामान्यमहिम्नः चेतक स्वभावेन एकत्वात्। यदि कार्यम् एकम् अस्ति तदा कारणमपि एकमेव अस्ति इति न्यायः अस्ति। तर्हि आत्मनः, एकस्य आत्मनः चेतक स्वभावेन तेपि एकमेव इति स्वीकृतः अस्ति। चैतन्यसामान्यमहिम्नः चेतक स्वभावेन एकत्वात्, केवल ज्ञानेन आत्मनः चेतकत्वात् एकत्वेन इति अभ्युपगम्यते। अग्रे केवलस्य आत्मनः आत्मनि सञ्चेतनात् केवली।
आत्मनः किमस्ति? एकत्वमस्ति। अद्य एतावत्पर्यन्तं किम् आगतं यत् आत्मनः किमस्ति? एकत्वमस्ति। अनादिनिधनस्य, निष्कारणस्य, असाधारणस्य, स्वसञ्चेत्यमानस्य तथा च चैतन्यसामान्यमहिम्नः आत्मनः किमस्ति? एकत्वमस्ति। तस्यैव आत्मनः चेतकस्वभावेन कथं चेतकत्वमस्ति? आत्मनः आत्मना आत्मनि सञ्चेतनात्। केवली भगवान् कर्तृत्वेन, करणत्वेन, अधिकरणत्वेन तथा च कर्मत्वेन सर्वत्रैव आत्मा एव अस्ति तेषां कृते। अतः केवलस्य आत्मनः नाम कर्मत्वेन आत्मा अस्ति, आत्मना नाम करणत्वेन अपि आत्मा अस्ति, आत्मनि अधिकरणत्वेन अपि आत्मा अस्ति। एतादृशी स्थितिः अस्ति। तर्हि आत्मनः आत्मना आत्मनि सञ्चेतनात् केवली, केवली सर्वज्ञ परमात्मनः केवली इति नामकरणे किं कारणमस्ति, को अभिप्रायः अस्ति इति एतावत्पर्यन्तम् आचार्येण कथितं। तथा अयं जनोपि, अयं जनो नाम किमस्ति? श्रुतकेवली, श्रुतज्ञानी वा? उत्थानिकायां किमस्ति? केवलज्ञानी श्रुतज्ञानिनोः। तथा अयं जनोपि नाम श्रुतज्ञानी, श्रुत वस्तुतस्तु अत्र श्रुतकेवली इत्येव अभ्युपगतं, परन्तु सामान्येन श्रुतज्ञानी इति श्रुतज्ञानस्य या पराकाष्ठा वर्तते तत् स्वीकृत्य अत्र कथनमस्ति। तथा अयं जनोपि नाम श्रुतकेवली, श्रुतज्ञानी अपि कथमस्ति श्रुतज्ञानं? तर्हि क्रमपरिणममाण कतिपय चैतन्यविशेषशालिना। केवल ज्ञानं कथमासीत्? युगपत्परिणत समस्त चैतन्यविशेषशालिना। एतादृशः एव विशेषः अस्ति। अतः ध्यानेन अत्र पठनीयमस्ति। केवल ज्ञानं कीदृशमासीत्? युगपत्परिणत समस्त चैतन्यविशेषशाली केवल ज्ञानं। तथा च श्रुतज्ञानं कीदृशमस्ति? क्रमपरिणममान कतिपय चैतन्यविशेषशालिना श्रुतज्ञानेन। केवल ज्ञानं युगपत्परिणतम् अस्ति, श्रुतज्ञानं क्रमेण परिणममानः अस्ति। परिणतं नास्ति परन्तु परिणममानः अस्ति। प्रवर्तमानस्य क्रियायाः द्योतनाय अत्र प्रत्ययस्य उपयोगः क्रियते। परिणममान नाम प्रतिपलं तस्मिन् परिवर्तनं जायते एव। अतः क्रमेण परिणममान। अधुना मद्ज्ञानस्य विषयः एषः वर्तते, तदनन्तरं किमपि अन्यत् भविष्यति इति क्रमेण परिणममानमस्ति। क्रमपरिणममान कतिपय, तत्र किमस्ति? समस्त चैतन्यविशेष। अत्र किमस्ति? कतिपय चैतन्यविशेषशालिना श्रुतज्ञानेन। अतः श्रुतज्ञानस्य स्वरूपं किमस्ति? क्रमेण परिणमते इति श्रुतज्ञानमस्ति। तथा च तस्मिन् कतिपय चैतन्यविशेषाः एव सन्ति, समस्त चैतन्यविशेषाः तत्र न सन्ति। अतः क्रमपरिणममान कतिपय चैतन्यविशेषशालिना श्रुतज्ञानेन। श्रुतज्ञानिनः किं कुर्वन्ति? तथा अनादिनिधन तत्तु समानमेव अस्ति। केवलज्ञानिनः श्रुतज्ञानिनश्च समानमेव अस्ति। केवलज्ञानेन यत् केवली करोति तदैव श्रुतज्ञानेन वयम् अपि कुर्मः, अथवा श्रुतकेवलिनः अपि कुर्वन्ति। श्रुतज्ञानेन अनादिनिधन, निष्कारण, असाधारण, स्वसञ्चेत्यमान चैतन्य सामान्य महिमनः चेतक स्वभावेन एकत्वात्। आत्मनः किमस्ति? एकत्वमस्ति। कथम् एकत्वमस्ति? अनादिनिधनत्वेन, निष्कारणत्वेन, असाधारणत्वेन, स्वसञ्चेत्यमानत्वेन चैतन्य सामान्य महिमनः किमस्ति? एकत्वमस्ति। तर्हि एकत्वात् किमस्ति? केवलस्य आत्मनः नाम कर्मत्वेन आत्मा अस्ति, आत्मना करणत्वेन अपि आत्मा अस्ति, आत्मनि अधिकरणत्वेन अपि आत्मा अस्ति। केषां कृते? श्रुतज्ञानिनां कृते। आत्मनि सञ्चेतनात् श्रुतकेवली इति। तर्हि आत्मनः पश्यन्तु, आत्मना आत्मनि सञ्चेतनात् केवली, अग्रेपि आत्मना आत्मनि सञ्चेतनात् श्रुतकेवली। तर्हि सादृश्यम् अवगतं।
केवलिनः शुद्धकेवलिनश्च सादृश्यम् आगतं। तर्हि किमर्थं वयं विशेषाकाङ्क्षा विशेषज्ञानस्य विशेषजिज्ञासायाः जिज्ञासया किमर्थं क्षोभः करणीयः? अतः एतत् निष्कृष्टार्थः आगतः यत् विशेषाकाङ्क्षा क्षोभम् अस्माभिः न करणीयम्। आगतं पूर्वम् आचार्येण शुद्धोपयोगस्य फलं दर्शितं। किमस्ति फलं? क्षायिक ज्ञानं क्षायिक सुखञ्च। तर्हि साधकजीवः चिन्तयति यत् यदा अहं शुद्धोपयोगम् अङ्गीकरोमि तदा अहमपि तस्य फलं नाम क्षायिक ज्ञानं क्षायिक सुखं च अवाप्नोमि। परन्तु अधुना तु फलं न प्राप्तमति, अतः क्षोभः आसीत्। परन्तु आचार्येण अत्र कथितं यत् केवलज्ञानिनः शुद्धज्ञानिनश्च कोऽपि भेदः नास्ति। अविशेषदर्शनम् अत्र आचार्येण कृतम्, अतः विशेष आकाङ्क्षा क्षोभः न करणीयः अस्माभिः। एतत् निष्कृष्टार्थः। वस्तुतस्तु मूलगाथायां तु शुद्धकेवलिनः स्वरूपमेव दर्शितं, परन्तु तत् स्वरूपं किमर्थं दर्शितम् अत्र? अतः एतदेव कारणमस्ति यत् विशेषाकाङ्क्षा क्षोभः नाम एतदपि मया ज्ञातव्यम् अस्ति, ओहो मया तु एतद् न ज्ञातम्, एतद् ग्रन्थः तु मया न अधीतः वर्तते, अहं तु व्याकरणं न जानामि, अहं तु न्यायमपि न जानामि, अहं तु संस्कृतभाषां न जानामि, अहं तु करणानुयोगं न जानामि। प्रयासः तु करणीयः एव, परन्तु क्षोभः न करणीयः, एतादृशः एव अत्र तात्पर्यः वर्तते। अतः अलं विशेषाकाङ्क्षा क्षोभेण। उत्थानिकायां किमस्ति? विशेषाकाङ्क्षा क्षोभं क्षपयति। तस्य नाशस्य उपायः कः इति अत्र वर्ण्यते। गाथायाः उपसंहारः अपि एतदेव वर्तते यत् अलं विशेषाकाङ्क्षा क्षोभेण। पश्यन्तु, लोके अलं बस करो इति कदा वयं इति पदं कदा प्रयुज्यते? यत् कस्यापि विषयस्य पराकाष्ठा जायते तदेव अलम् इत्यस्य प्रयोगः क्रियते। तर्हि अत्रापि आचार्यः कथयति यत् अलं क्षोभेण, अलं विशेषाकाङ्क्षा क्षोभेण, क्षोभः न करणीयः। अलं स्वरूप। तर्हि किं कर्तव्यम् अस्ति अस्माकं? किमपि तु कर्तव्यम् अस्ति एव। यावत् पर्यन्तं मोक्षं नास्ति, शुद्धोपयोगस्य फलं नास्ति, क्षायिक ज्ञानं क्षायिक सुखं नास्ति, तावत् पर्यन्तं किं कर्तव्यम् अस्ति? क्षोभः तु न करणीयः। तर्हि किं कर्तव्यम् अस्ति? स्वरूपनिश्चलैः एव अवस्थीयते। आचार्येण किं न करणीयं तथा च किं करणीयम् इत्यपि वर्णितमस्ति। विशेष आकाङ्क्षा क्षोभः तु न करणीयः, परन्तु किं करणीयं? स्वरूपनिश्चलैः एव अवस्थीयते। स्वरूपनिश्चलं नाम ध्यानम् अस्माकं करणीयमस्ति, अस्माभिः करणीयमस्ति। विशेषाकाङ्क्षा क्षोभः नाम ज्ञानस्य प्रति विशेषपुरुषार्थः न करणीयः, परन्तु सम्यक् ज्ञानस्य प्रति पुरुषार्थः करणीयः। सम्यक् ज्ञानेन एव ध्यानं स्वरूपनिश्चलता भवति। अतः अधिक ज्ञानस्य कृते वयं पुरुषार्थं न कुर्मः इत्याचार्यस्य अभिप्रायः, परन्तु स्वरूपनिश्चलैः एव अवस्थीयते। कथम् अवस्थातव्यम् अस्माभिः? स्वरूपनिश्चलैः। स्वरूपनिश्चलता यथा भवेत् तथैव अवस्थातव्यं, तथैव स्थातव्यम् अस्माभिः। अतः स्वरूपनिश्चलैरेव अवस्थीयते इति आचार्यस्य उपदेशः अस्माकं कृते वर्तते। तर्हि अत्र एकम् उदाहरणमपि वयं पश्यामः। यथा कोऽपि बहुधनाढ्यः वर्तते, तस्य कृते तु अनेकानि यानानि सन्ति, भोजनस्य कृते अपि मिष्टान्नानि सन्ति, बहु धनं तत्समक्षे तत्समीपम् अस्ति। अन्यः एकः जनः अस्ति, यः निर्धनः तु नास्ति, परन्तु मध्यमवर्गीयः अस्ति, मिडल् क्लास् इति अस्ति। तर्हि द्वयोः मध्ये यदा ते भोजनं अङ्गीकुर्मः तर्हि उदरपूरणाय तेषां कृते भोजनमेव अस्ति, अथवा मध्यमवर्गीयस्य कृते भोजनमस्ति, धनाढ्यस्य कृते किमपि अन्यत् अस्ति।
किमपि अन्यदस्ति भोजनम् अस्ति वा, भोजनमेव अस्ति। तर्हि एतत्पर्यन्तं तु भेदः तत्र भवितुं शक्यते यत्र धनाढ्यः यः वर्तते सः भोजने प्रतिदिनं भिन्नं भिन्नं वस्तु स्वीकरोति, परन्तु मूलतः तु तत्र भोजनमेव अस्ति। तथैव अत्रापि केवलज्ञानिनः किमस्ति, तेषां कृते युगपत् परिणत समस्तचैतन्यविशेष सर्वद्रव्यपर्यायेषु केवलस्य इति तेषां ज्ञानस्य विषयः किमस्ति, सर्वेषां द्रव्याणां सर्वाः अपि पर्यायाः तेषां ज्ञानस्य विषयाः वर्तन्ते। श्रुतज्ञानिनः किमस्ति, द्रव्येषु असर्वपर्यायेषु सर्वेषां द्रव्याणां किञ्चिदेव पर्यायः तत्र विषयाः भवन्ति, परन्तु मूलतः यथा उदाहरणे अस्ति यत् मूलतः तु ते भोजने भोज्यसामग्री नाम भक्ष्यसामग्री एव खादन्ति, तथैव अत्रापि मूलतः तु केवलज्ञानी अपि श्रुतज्ञानी अपि आत्मनि एव सञ्चेतयन्ति, तत्र तु कोऽपि भेदः नास्ति। अतः विशेषाकाङ्क्षाक्षोभं न करणीयम् इति आचार्येण कथितम् अस्ति। आचार्य जयसेन कृत टीकायाम् एकम् उदाहरणम् अस्ति, तद्वयं पठामः। किञ्च इति तत्र टीका नास्ति, अस्तु तर्हि अत्रैव अहं श्रावयामि। किञ्च एकवारं शृण्वन्तु, तदा वयं चर्चां करिष्यामः। यथा कोऽपि देवदत्त आदित्योदयेन दिवसे पश्यति रात्रौ किमपि प्रदीपेन इति। कोऽपि देवदत्ता नामकः पुरुषः अस्ति, सः दिवसे नाम आदित्यस्य उदयेन सूर्यस्य उदयेन दिवसे पश्यति, सूर्यस्य प्रकाशे दिवसे पश्यति। रात्रौ तु सूर्यस्य प्रकाशः नास्ति, परन्तु रात्रौ अपि पश्यति। केन पश्यति? प्रदीपेन इति, प्रदीपेन रात्रौ पश्यति। तथा एतत्तु उदाहरणं जातं। किमपि अवगतम् एतेन उदाहरणेन? किम् अवगतम्? कथम् अस्ति एतद् उदाहरणम् अस्य सिद्धान्तस्य? किम्? सम्यक् अस्ति। तथा आदित्योदयस्थानीयेन केवलज्ञानेन, भवद्भिः उक्तम् आदित्यस्य तुलना केवलज्ञानेन कृतं, तदेव अस्ति। आदित्योदयस्थानीयेन केवलज्ञानेन, आदित्यस्य उदयः सञ्जातः नाम केवलज्ञानं सञ्जातम्। आदित्योदयस्थानीयेन केवलज्ञानेन दिवसस्थानीये मोक्षपर्याये, आदित्योदयः कदा भवति? दिवसे भवति। आदित्योदयस्थानीये केवलज्ञानेन दिवसस्थानीये मोक्षपर्याये, तथैव केवलज्ञानमपि कदा भवति? मोक्षपर्याये एव भवति। दिवसस्थानीये मोक्षपर्याये भगवान् आत्मानं पश्यति। केवलज्ञानेन मोक्षपर्याये भगवान् किं पश्यति? आत्मानं पश्यति। संसारी विवेकी जनः, अत्र किमपि विशेषणमस्ति, विवेकी जनः। सर्वेषां कृते एतादृशी स्थितिः नास्ति, परन्तु विवेकी जनः ये शुद्धज्ञानिनः सम्यक् ज्ञानिनः सन्ति तेषामेव ईदृशी स्थितिः अस्ति। संसारी विवेकी जनः पुनः निशास्थानीये संसारपर्याये, दिवसस्थानीये किमस्ति? मोक्षपर्यायः अस्ति। निशास्थानीये किमस्ति? संसारपर्यायः अस्ति। पुनः निशास्थानीये संसारपर्याये प्रदीपस्थानीयेन किमस्ति? प्रदीपस्थानीये किमस्ति? श्रुतज्ञानम् अस्ति। श्रुतज्ञानस्य किमपि विशेषणम् अत्र अस्ति। रागादि विकल्परहित परम समाधिना, श्रुतज्ञानेन इति न उक्तवन्तः आचार्याः, परन्तु किम् उक्तं? रागादि विकल्परहित परम समाधिना। यतोहि श्रुतज्ञानं तु अस्माकं कृते अपि अस्ति, परन्तु किं तेन श्रुतज्ञानेन अस्माकम् आत्मनः बोधः वर्तते? न वर्तते, अधुना तु नैव वर्तते। यदि केषाञ्चित् अस्ति तर्हि सम्यक् एव अस्ति, परन्तु अधुना अस्माकं कृते तु नैव अस्ति। अतः श्रुतज्ञानेन इति न लिखितम् अस्ति, परन्तु रागादि विकल्परहित परम समाधिना इति लिखितम् अस्ति।
तथा रागादिविकल्परहित परं समाधिना श्रुतज्ञानस्यैव एतद् विशेषणमस्ति। समाधि अत्र ज्ञानस्यैव पर्यायत्वेन स्वीक्रियते। रागादिविकल्परहित परं समाधिना निजात्मानं पश्यति इति। यथा भगवान् आत्मानं पश्यति तथैव श्रुतज्ञानी अपि आत्मानं पश्यति इति। अत्र अयम् अभिप्रायः आचार्य जैसेनपि उपसंहारत्वेन किमपि कथयन्ति। आत्मा परोक्षः, एतत्तु स्वीकृतम् आत्मा अधुना तु प्रत्यक्षः नास्ति, आत्मा परोक्षः। कथं ध्यानं क्रियते इति सन्देहं कृत्वा परमात्मभावना न त्याज्या इति। आत्मा तु परोक्षः वर्तते, कथं तस्य ध्यानम् अस्माकं कृते भवेत् इति सन्देहं कृत्वा तस्य ध्यानेन उन्मुखं न भवनीयम् अस्माभिः। अतः केन उपायेन तस्य ध्यानं भवेत्? तर्हि श्रुतज्ञानेन एव, रागादिविकल्परहित परं समाधिरूप श्रुतज्ञानेनैव तस्य ध्यानं भवेत् इति निश्चयं कृत्वा तत्प्रति सन्देहं न करणीयम् इति। आत्मा परोक्षः, कथं ध्यानं क्रियते इति सन्देहं कृत्वा परमात्मभावना न त्याज्या इति अत्र अभिप्रायः वर्तते। अतः एतदेव सारभूतः अत्र अस्ति यत् विशेष आकांक्षा क्षोभः न करणीयः परन्तु स्वरूपनिश्चलतायाः एव प्रयासः करणीयः वर्तते अस्माभिः। तच्च श्रुतस्य अध्ययनेन विना न सम्भवति। अतः प्रथमस्तावत् श्रुतस्य अध्ययनं करणीयं, तदनन्तरं तस्य प्रयोजनं किमस्ति इति विचारणीयम्। अतः एतदेव अस्माकं कर्तव्यं वर्तते अधुना इत्युक्त्वा विरमाम्यहम्।